ततस्य मध्ये भवनस्य मारुतिः लतागृहान् चित्रगृहान् निशागृहान् जगाम सीतां प्रति दर्शनोत्सुको न चैव तां पश्यति चारु दर्शनां स चिन्तयामास ततो महागतिः प्रियामपश्यन् रघुनन्दनस्य रघुनन्दनस्य ताम् ध्रुवं हि सीतां म्रियते यथानने विचिन्वतो दर्शनमेति मैथिले सा राक्षसानां प्रवरेण जानकी स्वशील संरक्षण तत्परा सती अनेन नूनं प्रतिदुष्टकर्मणा हता भवेदार्यपदे परिस्थिता विरूपरूपा विकृता विवर्चसो महानना दीर्घ विरूपदर्शनाः समीक्ष्य सा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा सीताम दृष्ट्वाश्च नवाप्य पौरुषम् विहृत्य कालम् सह वानरैः स्थिरम् नमेस्तु सुग्रीव समीपगा गतिः सुतीक्ष्णदण्डो बलवांश्च वानरः दृष्टमन्तः पुरम् सर्वम् दृष्टा रावणयोषितः न सीता दृश्यते साध्वी वृथा जातो मम श्रमः किन्नु माम् वानराः सर्वे गतम् वक्ष्यन्तु सङ्गताः गत्वा तत्र त्वया वीर किं कृतं तद्वदस्वनः अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजाम् ध्रुवम् प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने किं वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सः गतम् पारम् समुद्रस्य वानराश्च समागताः अनिर्वेदश्रियो मूलम् अनिर्वेदः परम् सुखम् अनिर्वेदो हि सततम् सर्वार्थेषु प्रवर्तकः करोति सफलम् जन्तोः कर्म यत्र करोति सः तस्मादनिर्वेदकृतम् यत्रम् चेष्टेऽहमुत्तमम् भूयत्तावद्विचेष्यामि एषान् रावणपालितान् आपानशाला विहिताः तथा पुष्पगृहाणि च चित्रशालाश्च विहिता भूयक्रीडागृहाणि च निष्कुटान्तरज्याश्च विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे भूमि गृहांश्चैत्य गृहान् गृहातिगृहकानपि उत्पतन् निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः उपावृण्वंश्च द्वाराणि कवाटान्यवघाटयन् प्रविशन् निष्पतंश्चापि प्रपतन् उत्पतन्नपि सर्वमप्यवकाशम् प्रविचचार महाकपिः चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते रावणान्तःपुरे तस्मिन् यङ्कपिर्न जगामसः प्राकारान्तरलभ्याश्च वेदिकाश्चैत्य संश्रयाः दीर्घिकाः पुष्करिण्यश्च सर्वम् तेनावलोकितम् राक्षस्यो विविधाचारा विरूपा विकृतास्तथा दृष्टा हनुमतः तत्र न तु सा जनकात्मजा रूपेण प्रतिमालोके वरः विद्याधरस्त्रियः दृष्टा हनुमता तत्र न तु राघवनन्दिनी नागकन्या वरारोहाः पूर्णचन्द्रनिभारणाः दृष्टा हनुमता तत्र न तु सीता सुमध्यमा प्रमध्यराक्षसेन्द्रेण नागकन्या वराधृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपस्यंस्ताम् महाबाहुः पत्यंश्चान्या वरस्त्रियः विषसादमुहुर्धीमान् हनुमान् मारुतात्मजः उद्योगम् वानरेन्द्राणाम् प्लवनम् सागरस्य च व्यर्थम् वीक्ष्यानिलसुतः सीताम् पुनरुपागमतु अवतीर्य विमानाच्च हनुमान् मारुतात्मजः चिन्तामुपदिगामाधशोकोपहतचेतनः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे द्वादशः सर्गः आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् जयत्यतिमदो रामो लक्ष्मणश्च महाबलः राजा जेतुसुग्रीवो राघवेणाभिपालितः दासोऽहम् कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनूमान् शत्रुसैन्याराम् निहन्ता मारुतात्मजः न रावणसहस्रम् मे युद्धे प्रतिबलम् भवेत् शिलाभिस्तृप्रहरतः पादपैश्च सहस्रजः अर्जयित्वा पुरीम् लङ्काम् अभिवाद्य च मैथिलीम् स
समृद्धार्थो गमिष्यामि विशदाम सर्वरक्षसाम। श्री रामाय नमः।